अथ चतुर्विंशोऽध्यायः। मैत्रेय उवाच। विजितासोऽधिराजासीत् पृथुपुत्रः पृथुस्रवाः। यवीयोभ्यो ददात्काष्ठा भ्रातृभ्यो भ्रातृवत्सलः। हर्यक्षायादिशत्प्राचीं धूम्रकेशाय दक्षिणां प्रतीचिं मृगसंज्ञाय तुर्यां द्रविणसे विभू। अन्तर्धानगतिं सक्रालब्ध्वान्तर्धानसंगितः अपत्यत्रयमादत्त शिखण्डिन्यां सुसम्मतम्। पावकः पवमानश्च शुचिरित्यग्नयः पुरा। वसिष्ठशापादुत्पन्ना पुनर्योगगतिं गता। अन्तर्धानो नभस्वत्यां हविर्धानमविन्दयत। य इन्द्रमश्वहर्तारं विद्वानपि न जघ्निवान्। राज्ञां वृत्तिं करादानदण्डशुल्कादिदारुणां मन्यमानो दीर्घसत्रव्याजेन विससर्जः। तत्रापि हंसं पुरुषं परमात्मानमात्मदृक् यजंस्तल्लोकमातामापकुशलेन समाधिना। हविर्धानाद्धविर्धानी विदुरासु तखत्सुतान्। बर्हिषदं गयं शुक्लं कृष्णं सत्यं जितव्रतं। बर्हिषत्सु महाभागो हाविर्धानिः प्रजापतिः। क्रियाकाण्डेषु निष्णातो योगेषु च कुरुद्वः। यस्येदं देवयजनमनुयज्ञं वितन्वतः प्राचीनाग्रैकुशैरासेदासत्रितं वसुधातलम्। सामुद्रीं देवदेवोक्तामुपयेमे सतद्रुतिं। यां वीक्ष्य चारु सर्वाङ्गे किशोरीं सुष्ठलङ्कृतां। परिक्रमन्ते मुद्वाहे चकमेऽग्निः सुकेमिव। विबुधासुरगन्धर्व मुनिसिद्धनरोरगा। विजिताः सूर्ययादिक्षु क्वणयन्ते वनूपुरैः। प्राचीनबर्हिषः पुत्रा शतद्रुत्या दशाभवन्। तुल्यनामव्रता सर्वे धर्मस्नाता प्रचेतसः। पित्रादिष्टाः प्रजा सर्गे तपसेर्णवमाविशन्। 10 वर्षसहस्राणि तपसार्चन् तपस्पतिं। यदुक्तं पतिदृष्टेन गिरीशेन प्रसीदता। तद्ध्यायन्तु जपन्तश्च पूजयन्तश्च संयताः। विदुर उवाच। प्रचेतसां गिरित्रेण यथासीत् पथि सङ्गमः। यदुताः हरः प्रेतस्तन्नो ब्रह्मन् वदार्थवत्। सङ्गमः खलु विप्रर्षे शिवेनेह शरीरिणां। दुर्लभो मुनयो दद्युरसङ्गाद्यमभीप्सितम्। आत्मा रामोऽपि यस्त्वस्य लोककल्पस्य राधसे। सख्यायुक्तो विचरते घोरया भगवान् भवः। मैत्रेय उवाच। प्रचेतसः पितुर्वाक्यं शिरसादाय साधवः। दिशं प्रतीचिं प्रययुस्तपस्यादृतचेतसः। समुद्रमुपविस्तीर्णमपश्यन् सुमहत्सरः। महन्मन इव स्वच्छं प्रसन्नसलिलाशयम्। नीलरक्तोत्पलाम्भोज कल्हारेन्द्रिवराकरं। हंससारसचक्राह्वकारण्डवनिकूजितं। मत्तभ्रमरसौश्वर्यहृष्टरोमलताङ्घ्रिपं। पद्मकोशरजोदिक्षु विक्षिपत्य पत्पवनोत्सवम्। तत्र गान्धर्वमाकर्ण्य दिव्यमार्गमनोहरं। विशिस्म्यो राजपुत्रास्ते मृदङ्गपणवाद्यनु। तर्हेव सरसस्तस्मान्निष्क्रामन्तं सहानुगम्। उपगीयमानममरप्रवरं विबुधानुगैः। तप्तहेमनिकायाभं शितिकण्ठं त्रिलोचनं।
प्रसाद सुमुखं वीक्ष्य प्रणेमुर्जातकौतुकाः स तान् प्रपन्नार्तिहरो भगवान् धर्मवत्सलः धर्मज्ञानशीलसम्पन्नान् प्रीतः प्रीतानुवाचः। श्रीरुद्र उवाच यूयं वेदि सदः पुत्रा विदितं वञ्चिकीर्षितम् अनुग्रहाय भद्रं व एवं मे दर्शनं कृतं य परं रंहसः साक्षात् त्रिगुणाज्जीव संगितात् भगवन्तं वासुदेवं प्रपन्नः स प्रियो हि मे स्वधर्मनिष्ठ शतजन्मभिः पुमान् विरिञ्चितामेति ततः परं हि माम् अव्याकृतं भागवतोऽथ वैष्णवं पदं यथाहं विबुधा कलात्यये अथ भागवता यूयं प्रियास्थ भगवान् यथा न मद्भागवतानां च प्रेयानन्योऽस्ति कर्हिचित् इदं विविक्तं जप्तव्यं पवित्रं मङ्गलं परं निःश्रेयसकरं चापि श्रूयतां तद्वदामि वः। मैत्रेय उवाच इत्यनुक्रोशहृदयो भगवानाहताञ्छिवः बद्धाञ्जलीन् राजपुत्रान् नारायणपरो वचः जितं त आत्मविधूर्य स्वस्तये स्वस्तिरस्तु मे भवताराधसाराधं सर्वस्मा आत्मने नमः नमः पंकजनाभाय भूतसूक्ष्मेन्द्रियात्मने वासुदेवाय शान्ताय कूटस्थाय स्वरुचिषे संकर्षणाय सूक्ष्माय दुरन्तायान्तकाय च नमो विश्वप्रबोधाय प्रद्युम्नायान्तरात्मने नमो नमो निरुद्धाय हर्षिकेशेन्द्रियात्मने नमः परमहंसाय पूर्णाय निभृतात्मने स्वर्गापवर्गद्वाराय नित्यं शुचिसदे नमः नमो हिरण्यवीर्याय चातुर्होत्राय तन्तवे नम ऊर्जयिषेत्रय्यापतये यज्ञरेतसे तृप्तिदाय च दीवानां नमः सर्वरसात्मने सर्वसत्त्वात्मदेहाय विशेषाय स्थवीयसे नमस्त्रैलोक्यपालाय सहओजो बलाय च अर्थलिंगाय नभसे नमोऽन्तर्बर्हिरात्मने नमः पुण्याय लोकाय अमुष्यै भूरिवर्चसे प्रवृत्ताय निवृत्ताय पितृदेवाय कर्मणे नमो धर्मविपाकाय मृत्यवे दुःखदाय च नमस्त आशिषामि स मनवे कारणात्मने नमो धर्माय बृहते कृष्णाय कुण्ठमेधसे पुरुषाय पुराणाय सांख्ययोगेश्वराय च शक्तित्रयसमेताय मीढुषेऽहङ्कृतात्मने चेत आकोटिरूपाय नमो वाचो विभूतये दर्शनं नो दिदृक्षूणां देहि भागवतार्चितं रूपं प्रियतरं स्वानां सर्वेन्द्रियगुणाञ्जनं स्निग्धप्राव्रेड्घनश्यामं सर्वसौन्दर्यसङ्ग्रहं चार्वायतचतुर्बाहुं सुजातरुचिराननं पद्मकोशपलासाक्षं सुन्दरभ्रूसुनासिकं सुद्विजं सुकपोलास्यं समकर्णविभूषणं प्रीतिप्रहसितापाङ्गमलकैरुपशोभितं लसत्पङ्कजकिञ्जल्कदुकूलं मृष्टकुण्डलं स्फुरत्किरीटवलयहारनूपुरमेखलं शङ्खचक्रगदापद्ममालामण्युत्तमर्धितं मत् सिंहस्कन्धत्विशोबिभ्रसौभगग्रीवकौस्तुभं श्रियानपायिन्याक्षिप्तनिकषास्मोरसोल्लसत् पुरपूररेचकसंविघ्नबलिवल्गुदलोदरं प्रतिसङ्क्रामयद्विश्वं नाभ्यावर्तगभीरया श्यामश्रोणिधिरोचिष्णुर्दुकूलस्वर्णमेखलं समचारवङ्घ्रिजङ्घोरुनिम्नजानु सुदर्शनं
पदासरत्पद्मपलासरोचिषा नखद्युभिर्नोऽन्तरघं विधुन्वता प्रदर्शय स्वेयमपास्तसाध्वसं पदं गुरो मार्गगुरुस्तमोजुषाम् एतद्रूपमनुध्येयमात्मशुद्धिमभीप्सितां भक्ति यद्भक्तियोगो भयदः स्वधर्मानुतिष्ठतां भवान् भक्तिमता लभ्यो दुर्लभः सर्वदेहिनां स्वराज्यस्याप्यभिमत एकान्तेनात्मविद्गतिः तं दुराराध्यमाराध्यं ध्यसतामपि दुरापया एकान्तभक्तया को वाञ्छेत् पादमूलं विना बहिः यत्र निर्विष्टमरणं कृतान्तो नाभिमन्यते विश्वं विध्वंसयन् वीर्यशौर्यविस्फुर्जितभ्रुवा क्षणार्धेनापि तुलयेन स्वर्गं न पुनर्भवं भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुताशिषः अथानघाङ्घ्रेस्तव कीर्तितीर्थयोरन्तर्बहिः स्नानविधूतपाप्मनां भूतेष्वनुक्रोश सुसत्त्वशीलिनां स्यात्सङ्गमोऽनुग्रहये सनस्तव न यस्य चित्तं बहिरर्थविभ्रमं तमो गुहायां च विशुद्धमाविशत् यद्भक्तियोगानुगृहीतमञ्जसा मुनिर्विचष्टे ननु तत्र ते गतिं यत्रेदं व्यजते विश्वं विश्वस्मिन्नवभाति यत् तत् त्वं ब्रह्म परं ज्योतिराकाशमिव विस्तृतं यो माययेदं विरुरूपया सृजद्बिभर्ति भूयः क्षपयत्यविक्रियः यद्भेदबुद्धिः सदीवात्मदुःस्थया तमात्मतन्त्रं भगवन् प्रतीमहि क्रियाकलापैरिदमेव योगिनः श्रद्धान्विता साधु यजन्ति सिद्धये भूतेन्द्रियान्तःकरणोपलक्षितं वेदे च तन्त्रे च तयैव कोविदा त्वमेक आद्य पुरुषः सुप्तशक्तिस्तया रजः सत्त्वतमो विभिद्यते महानहं खं मरुदग्निवार्धराः सुरर्षयो भूतगणा इदं यतः सृष्टं स्वशक्तेदमनुप्रविष्टश्चतुर्विधं पुरमात्मांसकेन अथो विदुस्तं पुरुषं सन्तमन्तर्भुङ्क्ते हृषिकैर्मधुसारघं यः स एष लोकानतिचण्डवेगो विकर्षति त्वं खलु कालयानः भूतानि भूतैरनुमेय तत्तो घनावलिर्वायुरिवा विषय्यः प्रमत्तमुच्चैरिति कृत्य चिन्तया प्रवृद्धलोभं विषयेषु लालसं त्वमप्रमत्तः सहसाभिपद्यसे क्षुल्लेलिहानो हिरिवास्खुमन्तकः कस्त्वत्पदाब्जः विजहाति पण्डितो यस्तेव मानव्ययमानकेतनः विशङ्कयास्मद्गुरोरर्चति स्म यद् विनोपपत्तिं मनवश्चतुर्दश अथ त्वमसि नो ब्रह्मन् परमात्मन् विपश्चितां विश्वं रुद्रभयध्वस्तमकुतश्चेद्भयागतिः इदं जपत भद्रं वो विशुद्धा नृपनन्दनाः स्वधर्ममनुतिष्ठन्तो भगवत्यर्पिताशयाः तमेवात्मानमात्मस्थं सर्वभूतेष्वस्थितं पूजयध्वं गृह्णन्तश्च ध्यायन्तश्च सकृद्धरिं योगादेशमुपासाद्य धारयन्तो मुनिव्रताः समाहितधियः सर्व एतदभ्यसतादृताः इदमाह पुरास्माकं भगवान् विश्वश्रीक्पतिः भृग्वादिनामात्मजानां शिश्रेक्षो संशिश्रेक्षताम् ते वयं नोदिता सर्वे प्रजा सर्गे प्रजेश्वराः अनेन ध्वस्ततमसा शिश्रेक्षो विविधा प्रजा अथेदं नित्यदायुक्तो जपन्न वहितः पुमान् अचिराच्छ्रेय आप्नोति वासुदेवपरायणः
श्रेयसामिह सर्वेषां ज्ञानं निःश्रेयसं परं सुखं तरति दुष्पारं ज्ञाननौर्व्यसनार्णवम् य इमं श्रद्धया युक्तो मद्गीतं भगवत्स्तवम् अधियानो दुराराध्यं हरिमाराधयत्यसौ विन्दते पुरुषो मुष्माद्यद्यदिच्छत्य सत्वरं मद्गीतगीता सुप्रीतो श्रेयसामे कवल्लभात् इदं यः कल्य उत्थाय प्राञ्जलि श्रद्धयान्वितः शृणुयाच्छ्रावयन्मर्त्यो मुच्यते कर्मबन्धनैः गीतं मयेदं नरदेवनन्दना परस्य पुंसः परमात्मनस्तवं जपन्त एकाग्रधियस्तपोमश्चरध्वमन्ते तत आप्स्यथेप्सितम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे रुद्रगीतं नाम 24 अध्यायः।